जायत चंद्रमा मनसो जाता सक्षो सूर्यो अजायत मुखा इंद्रश्चात्मनिश प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं त्रेष्णोक्तौ समवर्तत पश्चां भूमिदिश श्रोत्रात् तथा लोकाकमकल्पयन् वेदागमेकं पुरुषं महान्तम् आदित्यवर्णन नमसस्तु भारे सर्वाणि रूपाणि विशिष्टतीरः नामानि कृत्वा विपदन यदास्ते तथा पुरस्ताद्य मुदा जहार शक्रर विद्वान् प्रतिशतरतः तमेवं विद्वानमदैकपति नान्यपन्थाजनाय विद्यते यज्ञेन यज्ञमैदन्त देवाः तानि धर्माणि प्रथमान्यासन् देवनामं महिमानस्तुन्ते यत्र पूर्वेशाद्यास्सन्ति देवा अद्य सम्भूतप्रत्यविजयरसाक्ष विश्वकर्मणः समवप्रदाति तस्य त्रष्टाभिदध्रुवमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहवेदं पुरुषं महान्तमम् आदित्यवर्णनन्दवशपरस्ताद् तमेवं विद्वादैकपति नान्यपन्धादित्यते जनाय प्रजापतिशरदिकरे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं महर्षीणां पदमिच्छन्ति वेदसः यो देवेभ्यातपति यो देवानां प्रोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जननन्तः एवाक्रेतदपुवनन् यद्वैवं ब्राह्मणो विद्यात् तस्य देवासन्वशे क्रेष्यते लक्ष्मीस्य पत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनुषाण अमं मनुषाण सर्वं मनुषाण ॐ